खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलममोचद तनुयरञ्जुषि समानि यस्य किरणा प्रभावादिहेतुं ब्रह्मा हरात्मकमलस्य चिन्ते रूपम्। प्रातान्नर्मामि तरणिं तनुवान् मनोभिः ब्रहोन्द्रपूर्वक सुरैर्नरतं चिरन्तं च वृष्टिप्रमोचन विनिग्रह हेतुभूतं त्रैलोक्ये पालन परम त्रिगुणात्मकं च। प्रातः भर्जामि सवितारमन्तशक्तिं पापौघशत्रु भैरोगहरं परं च तं सर्वलोकानाकात्माककालमूर्ति गोकण्ठबन्धन विमोचन मादिदेवम्। ॐ चित्रं देवानमुद्गादनीकं चक्षुमित्रस्य वरुणस्य गणे अप्राधावा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्थ अस्तु सहस्र च। सूर्यो देवी मुसुसं रोचमानं मत्तयोर्नयो संभयोति पश्चात् यात्रा नरो देवयन्तो युगानि वितन्वते प्रति भद्राय भद्रं। श्लोकत्रयमिदं भानौ प्रातः काले पठेतु य स सर्वविधिनिर्मुक्त परसुखमौ अप्रुयात्। प्रातः समरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलममोचद तनुयरञ्जुषि समानि यस्य किरणा प्रभावादिहेतुं ब्रह्मा हरात्मकमलस्य चिन्ते रूपम्। प्रातान्नर्मामि तरणिं तनुवान् मनोभिः ब्रहोन्द्रपूर्वक सुरैर्नरतं चिरन्तं च वृष्टिप्रमोचन विनिग्रह हेतुभूतं त्रैलोक्ये पालन परम त्रिगुणात्मकं च। प्रातः भर्जामि सवितारमन्तशक्तिं पापौघशत्रु भैरोगहरं परं च तं सर्वलोकानाकात्माककालमूर्ति गोकण्ठबन्धन विमोचन मादिदेवम्। ॐ चित्रं देवानमुद्गादनीकं चक्षुमित्रस्य वरुणस्य गणे अप्राधावा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्थ अस्तु सहस्र च। सूर्यो देवी मुसुसं रोचमानं मत्तयोर्नयो संभयोति पश्चात् यात्रा नरो देवयन्तो युगानि वितन्वते प्रति भद्राय भद्रं। श्लोकत्रयमिदं भानौ प्रातः काले पठेतु य स सर्वविधिनिर्मुक्त परसुखमौ अप्रुयात्। प्रातः समरामि खलु तत्सवितुर्वरेण्यं रूपं हि मण्डलममोचद तनुयरञ्जुषि समानि यस्य किरणा प्रभावादिहेतुं ब्रह्मा हरात्मकमलस्य चिन्ते रूपम्। प्रातान्नर्मामि तरणिं तनुवान् मनोभिः ब्रहोन्द्रपूर्वक सुरैर्नरतं चिरन्तं च वृष्टिप्रमोचन विनिग्रह हेतुभूतं त्रैलोक्ये पालन परम त्रिगुणात्मकं च। प्रातः भजामि सवितारमन्तशक्तिं पापौघशत्रु भैरोगहरं परं च तं सर्वलोकानाकात्माककालमूर्ति गोकण्ठबन्धन विमोचन मादिदेवम्। ॐ चित्रं देवानमुद्गादनीकं चक्षुमित्रस्य वरुणस्य गणे अप्राधावा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्थ अस्तु सहस्र च। सूर्यो देवी मुससं रोचमानं मत्तयोर्नयो संभयोति पश्चात् यात्रा नरो देवयन्तो युगानि वितन्वते प्रति भद्राय भद्रं। श्लोकत्रयमिदं भानु प्रातः काले पठेतु य स सर्वविधिर्मुक्त पर सुखमौ अप्रुयात्। प्रातः समरामि खलु तत्सवितुर्वरेण्यं रूपं हीमण्डलममोचद तनुयरञ्जुषि समानीयस्य किरणा प्रभावादिहेतुं ब्रह्मा हरात्मकमलच्छ चिन्त्यरूपम्। प्रातः नर्मामि तरणिं तनुवान् मनोभिः ब्रहोन्द्रपूर्वक सुरैर्नरतं चिरन्तं च वृष्टिप्रमोचन विनिग्रह हेतुभूतं त्रैलोक्ये पालन परम त्रिगुणात्मकं च। प्रातः भजामि सवितारमन्तशक्तिं पापौघशत्रु भैरोगहरं परं च तं सर्वलोकानाकात्माककालमूर्ति गोकण्ठबन्धन विमोचन मादिदेवम्। ॐ चित्रं देवानमुद्गादनीकं चक्षुमित्रस्य वरुणस्य गणे अप्राधावा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्थ अस्तु सहस्र च। सूर्यो देवी मुससं रोचमानं मत्तयोर्नयो संभयोति पश्चात् यात्रा नरो देवयन्तो युगानि वितन्वते प्रति भद्राय भद्रं। श्लोकत्रयमिदं भानु प्रातः काले पठेतु य स सर्वविधिर्मुक्त पर सुखमौ अप्रुयात्। प्रातः समरामि खलु तत्सवितुर्वरेण्यं रूपं हीमण्डलममोचद तनुयरञ्जुषि समानीयस्य किरणा प्रभावादिहेतुं ब्रह्मा हरात्मकमलच्छ चिन्त्यरूपम्। प्रातः नर्मामि तरणिं तनुवान् मनोभिः ब्रहोन्द्रपूर्वक सुरैर्नरतं चिरन्तं च वृष्टिप्रमोचन विनिग्रह हेतुभूतं त्रैलोक्ये पालन परम त्रिगुणात्मकं च। प्रातः भजामि सवितारमन्तशक्तिं पापौघशत्रु भैरोगहरं परं च तं सर्वलोकानाकात्माककालमूर्ति गोकण्ठबन्धन विमोचन मादिदेवम्। ॐ चित्रं देवानमुद्गादनीकं चक्षुमित्रस्य वरुणस्य गणे अप्राधावा पृथिवी अन्तरिक्षं सूर्य आत्मा जगततस्थ अस्तु सहस्र च सूर्यो देवी मुसुसं रोचमानं मत्तयोर्नयो संभयोति पश्चात् यात्रान्नरो देवयन्तो युगानि वितन्वते प्रति भद्राय भद्रं श्लोकत्रयमिदं भानौ प्रातः काले पठेतु य स सर्वविधिनिर्मुक्त परसुखमौ अप्रुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हीमण्डलममोचद तनुयरञ्जुषि समानीयस्य किरणा प्रभावादिहेतुं ब्रह्मा हरात्म कमलच्छ चिन्त्यरूपम्। प्रातः नर्मामि तरणिं तनुवान् मनोभिः ब्रहोन्द्रपूर्वक सुरैर्नरतं चिरन्तं च वृष्टिप्रमोचन विनिग्रह हेतुभूतं त्रैलोक्ये पालन परम त्रिगुणात्मकं च। प्रातः भजामि सवितारमन्तशक्तिं पापौघशत्रु भैरोगहरं परं च तं सर्वलोकानाकात्माककालमूर्ति गोकण्ठबन्धन विमोचन मादिदेवम्। ॐ चित्रं देवानमुद्गादनीकं चक्षुमित्रस्य वरुणस्य गणे अप्राधावा पृथिवी अन्तरिक्षं सूर्य आत्मा जगततस्थ अस्तु सहस्र च सूर्यो देवी मुसुसं रोचमानं मत्तयोर्नयो संभयोति पश्चात् यात्रान्नरो देवयन्तो युगानि वितन्वते प्रति भद्राय भद्रं श्लोकत्रयमिदं भानौ प्रातः काले पठेतु य स सर्वविधिनिर्मुक्त परसुखमौ अप्रुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हीमण्डलममोचद तनुयरञ्जुषि समानीयस्य किरणा प्रभावादिहेतुं ब्रह्मा हरात्म कमलच्छ चिन्त्यरूपम्। प्रातः नर्मामि तरणिं तनुवान् मनोभिः ब्रहोन्द्रपूर्वक सुरैर्नरतं चिरन्तं च वृष्टिप्रमोचन विनिग्रह हेतुभूतं त्रैलोक्ये पालन परम त्रिगुणात्मकं च। प्रातः भजामि सवितारमन्तशक्तिं पापौघशत्रु भैरोगहरं परं च तं सर्वलोकानाकात्माककालमूर्ति गोकण्ठबन्धन विमोचन मादिदेवम्। ॐ चित्रं देवानमुद्गादनीकं चक्षुमित्रस्य वरुणस्य गणे अप्राधावा पृथिवी अन्तरिक्षं सूर्य आत्मा जगततस्थ अस्तु सहस्र च सूर्यो देवी मुसुसं रोचमानं मत्तयोर्नयो संभयोति पश्चात् यात्रान्नरो देवयन्तो युगानि वितन्वते प्रति भद्राय भद्रं श्लोकत्रयमिदं भानौ प्रातः काले पठेतु य स सर्वविधिनिर्मुक्त परसुखमौ अप्रुयात्। प्रातः स्मरामि खलु तत्सवितुर्वरेण्यं रूपं हीमण्डलममोचद। तनुयरञ्जुषि समानीयस्य किरणा प्रभावादिहेतुं ब्रह्मा हरात्म कमलस्य चिन्ते रूपम्। प्रातान्नर्मामि तरणिं तनुवान् मनोभिः ब्रहोन्द्रपूर्वक सुरैर्नरतं चिरन्तं च वृष्टिप्रमोचन विनिग्रह हेतुभूतं त्रैलोक्ये पालन परम त्रिगुणात्मकं च। प्रातः भजामि सवितारमन्तशक्तिं पापौघशत्रु भैरोगहरं परं च तं सर्वलोकानाकात्माककालमूर्ति गोकण्ठबन्धन विमोचन मादिदेवम्। ॐ चित्रं देवानमुद्गादनीकं चक्षुमित्रस्य वरुणस्य गणे अप्राधावा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्थ अस्तु सहस्र च। सूर्यो देवी मुसुसं रोचमानं मत्तयोर्नयो सम्भयोति पश्चात् यात्रा नरो देवयन्तो युगानि वितन्वते प्रति भद्राय भद्रं। श्लोकत्रयमिदं भानौ प्रातः काले पठेतु य स सर्वविधिनिर्मुक्त परसुखमौ अप्रुयात्। प्रातः समरामि खलु तत्सवितुर्वरेण्यं रूपं हिमण्डलमोक्षद तनुयरञ्जुषि समानीयस्य किरणा प्रभावादिहेतुं ब्रह्मा हरात्म कमलस्य चिन्ते रूपम्। प्रातान्नर्मामि तरणिं तनुवान् मनोभिः ब्रहोन्द्रपूर्वक सुरैर्नरतं चिरन्तं च वृष्टिप्रमोचन विनिग्रह हेतुभूतं त्रैलोक्ये पालन परम त्रिगुणात्मकं च। प्रातः भजामि सवितारमन्तशक्तिं पापौघशत्रु भैरोगहरं परं च तं सर्वलोकानाकात्माककालमूर्ति गोकण्ठबन्धन विमोचन मादिदेवम्। ॐ चित्रं देवानमुद्गादनीकं चक्षुमित्रस्य वरुणस्य गणे अप्राधावा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्थ अस्तु सहस्र च। सूर्यो देवी मुसुसं रोचमानं मत्तयोर्नयो सम्भयोति पश्चात् यात्रा नरो देवयन्तो युगानि वितन्वते प्रति भद्राय भद्रं। श्लोकत्रयमिदं भानौ प्रातः काले पठेतु य स सर्वविधिनिर्मुक्त परसुखमौ अप्रुयात्। प्रातः समरामि खलु तत्सवितुर्वरेण्यं रूपं हिमण्डलमोक्षद तनुयरञ्जुषि समानीयस्य किरणा प्रभावादिहेतुं ब्रह्मा हरात्म कमलस्य चिन्ते रूपम्। प्रातान्नर्मामि तरणिं तनुवान् मनोभिः ब्रहोन्द्रपूर्वक सुरैर्नरतं चिरन्तं च वृष्टिप्रमोचन विनिग्रह हेतुभूतं त्रैलोक्ये पालन परम त्रिगुणात्मकं च। प्रातः भजामि सवितारमन्तशक्तिं पापौघशत्रु भैरोगहरं परं च तं सर्वलोकानाकात्माककालमूर्ति। कण्ठबन्धन विमोचन मादिदेवम्। ॐ चित्रं देवानमुद्गादनीकं चक्षुमित्रस्य वरुणस्य गणे अप्राधावा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्थ अस्तु सहस्र च सूर्यो देवी मुससं रोचमानं मत्तयोर्नयो संभयोति पश्चात् यात्रान्नरो देवयन्तो युगानि वितन्वते प्रति भद्राय भद्रं। श्लोकत्रयमिदं भानु प्रातः काले पठेतु य स सर्वविधिनिर्मुक्त परसुखमौ अप्रुयात्। प्रातः समरामि खलु तत्सवितुर्वरेण्यं हि मण्डलमोचद तनुयरञ्जुषि समानीयस्य किरणा प्रभावादिहेतुं ब्रह्मा हरात्मकमलस्य चिन्त्यरूपम्। प्रातः नर्मामि तरणिं तनुवान् मनोभिः ब्रहोन्द्रपूर्वक सुरैर्नरतं चिरन्तं च वृष्टिप्रमोचन विनिग्रह हेतुभूतं त्रिलोके पालन परम त्रिगुणात्मकं च। प्रातः भर्जामि सवितारमन्तशक्तिं पापौघशत्रु भैरोगहरं परं चं तं सर्वलोकानाकात्माककालमूर्ति गोकण्ठबन्धन विमोचन मादिदेवम्। ॐ चित्रं देवानमुद्गादनीकं चक्षुमित्रस्य वरुणस्य गणे अप्राधावा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्थ अस्तु सहस्र च सूर्यो देवी मुससं रोचमानं मत्तयोर्नयो संभयोति पश्चात् यात्रान्नरो देवयन्तो युगानि वितन्वते प्रति भद्राय भद्रं। श्लोकत्रयमिदं भानु प्रातः काले पठेतु य स सर्वविधिनिर्मुक्त परसुखमौ अप्रुयात्।